वेङ्कटेशो विरूपाक्षो विश्वेशो विश्वभावनः विश्वसृड्विश्वसंहार्ता विश्वप्राणो विराट्प्रभुः शेषाद्रिनिलयो शेषभक्तदुःखप्रणाशनः शेषस्तुत्यशेषशायी विशेषज्ञो विभुस्वभुः विष्णुर्जिष्णुश्च वर्धिष्णुरुत्सहिष्णुः सहिष्णुकः ब्राजिष्णुश्चाग्रहिष्णुश्चावर्तिष्णुश्च वरिष्णुकः कालयन्ता कालगोप्ता कालकालान्तकोकिलः कालगम्या कालकण्ठा वन्द्यकालाकलेश्वरः शम्भुस्वयम्भूरम्भो जनाभिसंवितवारिधिः अम्बोधिनन्दिनीजानि शोणाम्भोजपदप्रदः कम्बुग्रीवशम्बरारिरूपशम्बरजेक्षणः बिम्बाधरो बिम्बरूपी प्रतिबिम्बाक्रियातिगः गुणवान् गुणगम्यश्च गुणातीतो गुणप्रियः दुर्गुणध्वंसकृत्सर्वा सुगुणो गुणभासकः परेशा परमात्मा च परं ज्योतिपरागतिः परं पदं वियद्वासा पारम्पर्यशुभप्रदः ब्रह्माण्डगर्भो ब्रह्मण्यो ब्रह्मसुर्ब्रह्मबोधितः ब्रह्मस्तुत्यो ब्रह्मवादी ब्रह्मचर्यापरायणः सत्यव्रतार्थसन्तुष्टा सत्यरूपी जुषाङ्गवान् सोमकप्राणहारी च नीताम्नायोऽब्धिसञ्चरः देवासुरावरस्तुत्या पतन्मन्दरधारकः धन्वन्तरिकच्छपाङ्गा पयोनिधिविमन्तकः अपरामृतसन्धाता धृतसम्मोहिनी वपुः हरमोहकमायावी रक्षसन्दोहभञ्जनः हिरण्याक्षाविदारी च यज्ञो यज्ञविभावनः यज्ञयोर्विसमुद्धार्ता लीलाक्रोडाप्रतापवान् दण्डकासुरविध्वंसी वक्रदंशाक्षमादरः गन्धर्वशापहरणा पुण्यगन्धो विचक्षणः करालवक्तसोमार्का नेत्रषड्गुणवैभवः श्वेतगोनीजूर्नितभ्रुर्भूर्भुरध्वनिविभ्रमः दाग्र्यानीलकेशी च जाग्रदम्बुजलोचनः गृणवान् गृणिसम्मोहो महाकालाग्निदीतिः ज्वालकरालवदनो महाल्काल्कुलवीक्षणः सटा निर्भिन्नमेघौघो दंश्रारुग्मा प्रतित्कटः उच्छ्वासाकृष्टभूतेशो निःश्वासत्यक्तविश्वसृट् अन्तर्भ्रमच्च गद्धर्भो नन्तो ब्रह्मकपालहृत् उग्रो वीरो महाविष्णुर्जलनः सर्वतोमुखः नृसिंहो भीषणो भद्रो मृत्युः सनातनः सभास्तम्भोद्भवो भीमा शिरोमाली महेश्वरः द्वादशादित्यचूडाला कल्पधूमा सटाच्छविः हिरण्यकोरोस्थलभिन्नखः सिंहमुखो नगः प्रह्लादवरदो धीमान् भक्तसङ्घप्रतिष्ठितः ब्रह्मरुद्रादिसंसेव्य सिद्धसाध्या प्रभूचितः लक्ष्मी नृसिंहो देवेशो ज्वालाजिह्वत्रमालिकः खड्गी केटी महेश्वासी कपाली मुसली हली पाशी शूली महाबाहुर्ज्वरघ्नो रोगलुण्टकः मौजियुक्चात्रकोदण्डी कृष्णाजीनाधरो वटुः अधीतवेदो वेदान्तो धारको ब्रह्मनैष्टिकः अहीनशयनप्रीता आदितेया नगो हरिः संवित्र्यः सामवेद्यो बलिवेश्मा प्रतिष्ठितः बलिक्षालितपादब्जो विन्ध्यावलिविमानितः त्रिपादा भूमिस्वीकर्ता विश्वरूपा प्रदर्शकः धृतत्रिविक्रमस्वाङ्घ्रि नखभिण्डाण्डकर्मुरः पज्जातवाहिनी धारा पवित्रता जगत्त्रयः
विधिः सम्मानितः पुण्यो दैत्ययोद्धा जयोर्जितः सुरराज्यप्रदः शुक्रमदहृत्सुङ्गगतीश्वरः जामदग्न्याकुठारी च कार्तवीर्याविदारणः रेणुकाया शिरोहारी दुष्टक्षत्रियमर्दनः वर्चस्वी दानशीलश्च धनुष्मान् ब्रह्मवित्तमः अत्युदग्रसमग्रश्च न्यग्रोधो दुष्टनिग्रहः रविवंशसमुद्भूतो राघवो भरताग्रजः कौसल्यतनयो रामो विश्वामित्रप्रियङ्करः ताटकारी सुबाहुग्नो बलातिबलमन्त्रवान् अहल्याशापविच्छेदी प्रविष्टजनकालयः स्वयंवरसभासंस्था ईशचापप्रभञ्जनः जानकीपरिणेता च जनकाधीशसंस्तुतः जमदग्नितनुजाता योद्धा योध्याधिपाग्रणिः पितृवाक्यप्रतिपाल्या कर्तराज्या स लक्ष्मणः ससीतश्चित्रकूटस्थो भरताहितराज्यकः काकदर्हुप्रहर्ता च दण्डकारण्यवासकः पञ्चवट्यां विहारी च स्वधर्मपरिपोषकः विराधः गत्स्यमुख्या मुनिः सम्मानितपुमान् इन्द्रचापाधरः खड्गधरश्चाक्षयसायकः खरान्तको दूषणारिस्तिशिरस्करिपूर्वशः ततः शूर्पणखानासाच्छेत्तवल्कलधारकः जटावान् पर्णशालस्थो मारीचबलमर्दनः पक्षिराट्कतसंवादो रवितेजा महाबलः शबर्यानीतफलभुग्हानुमत्रुरितोषितः सुग्रीवाभयदो दैत्यकायक्षेपणभासुरः सप्ततालासमुच्चेता वालिहृत्कापि संवृतः वायुसूनुकृतसेवास्त्यक्तपम्पाकुशासनः उदन्वत्तिरघशूरो विभीषणवरप्रदः सेतुकृत्यैत्यः प्राक्तलङ्कोऽलङ्कारवान् स्वयम् अतिकायशिरश्चेता कुम्भकर्णविभेदनः दशकण्ठशिरोध्वंसी जाम्बवत्पुमुखावृतः जानकीशासुराध्यक्षा साकेतीशा पुरातनः पुण्यश्लोको वेदवेद्या स्वामितीर्थनिवासकः लक्ष्मीसराकेलिलोलो लक्ष्मीशोलोकरक्षकः देवकीगर्भसम्भूतो यशोदेक्ष्णाललालितः वसुदेवकृतस्तोत्रो नन्दगोपमनोहरः चतुर्भुजा कोमलाङ्गो गदावानिलकुन्तलः पूतना प्राणसंहार्ता तृणावर्ता विनाशनः गर्गारोपितनामाङ्को वासुदेवो ह्यधोक्षजः गोपिकास्तान्यपायी च बलभद्रानुजोच्युतः वैयाग्रणाकभूषश्च वत्सजित्वत्सवर्धनः क्षीरसाराशनरतो दधिभाण्डाप्रमर्दनः नवनीताप्रहर्ता च नीलनीरादभासुरः आभिरदृष्टरौजन्या नीलपद्मानिभाननः मातृदर्शितविश्वास्य उलूखलनिबन्धनः नलकूबरशाम्पातो गोधुलिच्चूरिताङ्गः गोसङ्घरक्षकश्रीशो बृन्दारण्यनिवासकः वत्सान्तको बकद्वेषी दैत्याम्बुदरमहानिलः महाजगरचण्डाग्निशकटप्राणकण्टकः इन्द्रसेव्या पुण्यगात्रकरज्जिचण्डदीतितैः तालपक्वापलाशी च कालियफनिदारुहा नागपत्नीस्तुतिप्रीता प्रलम्बासुरकण्डनः दावाग्निबलसंहारी फलाहारी गदाग्रजः गोपाङ्गनाचलाचोरापातो लीलाविशारदः वंशगानप्रवीणश्च गोपीहस्ताम्बुजार्चितः मुनिपत्न्या हृताहारो मुनिश्रेष्ठो मुनिप्रियः
गोवर्धनाद्रिसन्दार्ता सङ्क्रन्दनतमोपः सदुद्यानविलासी च रासक्रीडापरायणः वरुणाभ्यर्चितो गोपी प्रार्थितः पुरुषोत्तमः अक्रूरस्तुतिसम्प्रीता कुब्जा यौवनदायकः मुष्टिकोरप्रहारी च चानुरोदरधारणः मल्लयुद्धाग्रगण्यश्च पितृबन्धनमोचकः मत्तमातङ्गपञ्चास्य कंसग्रीवानिकृन्तनः उग्रसेनप्रतिष्ठात रत्नसिंहासनस्थितः कालनेमिखलद्वेषी मुचुकुन्दवरप्रदः साल्वसेवितदुर्दर्श राजस्मयनिवारणः रुक्मिगर्वापहारी च रुक्मिणीनयनोत्सवः प्रद्युम्नजनककामी प्रद्युम्नो द्वारकाधिपः मन्याहर्ता महामायो जाम्बवत्कूटसङ्गरः जाम्बूनदाम्बरोद्धारो गम्यो जाम्बवती विभुः कालिन्दीप्रतितारामा केलिर्जुङ्गावतंसकः मन्दारासुमनो भास्वन् शचीशाभीष्टदायकः सत्राजिन्मानसोल्लासी सत्याजानीषुभावः शतधन्वहरसिद्ध पाण्डवप्रियकोत्सवः भद्रप्रिया सुभद्राया भ्राता नाग्नजिति विभुः किरीटकुण्डलधर कल्पपल्लवलालितः भैष्मीप्रणयभासवान् मित्रविन्दाधिपोभयः स्वमूर्तिकेलिसम्प्रीतो लक्ष्मणोद्धारमानसः प्राग्ज्योतिषादिभध्वंसी तत्सैन्यातकरो मृतः भूमिस्तुतो भूरिभोगो भूषणाम्बरसंयुतः बहुरामकृतह्लादौ गन्धमूल्यानुलेपनः नारददृष्टचरितो देवेशो विश्वराट्गुरुः बाणबाहुविदारश्च तापज्वरविनाशकः उषोद्धर्हरिताव्यक्ता शिवा वाक्तुष्टमानसः महेशज्वरसंस्तुत्य शितज्वरभयान्तकः नृगराजोद्धारकश्च पाण्ड्रकादिवधोद्युतः विविधाचितलोद्विग्न ब्रह्मणीषु दयापरः जरासन्धबलद्वेषी केशिदैत्यभयङ्करः चक्री चैद्यान्तकः सभ्यो राजबन्धो विमोचकः राजसूयाहविर्भोक्ता स्निग्धाङ्गशुभलक्षणः दानभक्षणसम्प्रीता कुचेलाभीष्टदायकः सत्त्वादिगुणगम्भीरो द्रौपदीमानरक्षकः भीष्मध्येयो भक्तवश्यो भीमपूज्यो दयानिधिः दन्तवक्ता शिरश्चेत्ता कृष्णकृष्णसकस्वराट् वैजयन्ती प्रमोदी च बर्हिबर्हा विभूषणः प्रार्थकौरवसन्धानकारी दुःशासनान्तकः बुद्धो विशुद्धसर्वज्ञ क्रतुहिंसाविनन्दकः त्रिपुरश्रीमनाभाङ्ग सर्वशास्त्रविशारदकः निर्विकारो निर्ममश्च निराभासो निरामयः जगन्मोहकधर्मी च दिग्वस्त्रोऽधिकृतीश्वरः कल्किम्लेच्छ प्रहर्ता च दुष्टनिग्रहकारकः धर्मप्रतिष्ठाकरी च चातुर्वर्ण्यविभागकृत् युगान्तको युगाक्रान्तो युगकृद्युगभासकः कामरीकमकारी च निष्कामकामितार्थदः भर्गो वरेण्यसवितुषारङ्गी वैकुण्ठमन्दिरः हयग्रीवकैटभारी ग्राहग्नो गजरक्षकः सर्वसंशयविच्छेदः सर्वभक्तसमुत्सुकः कपर्दिकामहारी च कलाकष्टस्मृतिस्तुतिः अनादिरप्रमेयोऽजा प्रधानसन्निरूपकः निर्लेपो निःस्पृहो सङ्गो निर्भयो नीतिपारगः निष्प्रेष्यो निष्क्रियश्रान्तो निष्प्रपञ्चो निधिर्नयः कर्म्यकर्मी विकर्मीश्च कर्मेभ्यो कर्मभावनः
कर्मांग कर्म विन्यासो महाकर्मी महाव्रतिः कर्म भुक् कर्म फलदा कर्मेश कर्म निग्रह नरो नारायणो दाता कपिल कामदा शुचिः तप्ता जाप्ता क्षमालवान् गन्ता नीता लयो गतिः शिष्टो द्रष्टा रिपुद्वेष्टा रोष्टो वेष्टा महानटः रोद्धा बोद्धा महायोद्धा श्रद्धावान् सत्यदिशुभः मन्त्री मन्त्रो मन्त्रगम्यो मन्त्रकृत्रुर्धमन्त्रहुत् मन्त्रभुन्मन्त्रफलदो मन्त्रेशो मन्त्रविग्रह मान्त्राङ्गो मन्त्रविन्यासो महामन्त्रो महाक्रमः स्थिरधि स्थिरविज्ञान स्थिरप्रज्ञा स्थिरासनः स्थिरयोगा स्थिराधारा स्थिरमार्गा स्थिरागमः निःश्रेयसो निरीहोऽग्निर्निवर्वद्यो निरञ्जनः निर्वैरो निरहङ्कारो निर्दम्भो निरसूयकः अनन्तोऽनन्तबाहुरुरणनन्ताग्निनन्तरुक् अनन्तवक्तो नन्ताङ्गो नन्तरूपो ह्यनन्तकृत् ऊर्ध्वरेता ऊर्ध्वलिङ्गो ह्यर्धमूर्धोर्ध्वशासकः ऊर्ध्व ऊर्ध्वाध्वरक्षी च हृद्वाज्ज्वालो निराकुलः बीजं बीजप्रदो नित्यो निदानं निष्कृतिकृतिः महानानीयन् गरिमा सुषमा चित्रमालिकः नभस्सुज्नभसज्योतिर्नभस्वान्निरभानभः अभुर्विभुप्रभुशर्मा हीयान् भूर्भवाकृतिः महानन्दो महाशूरो महोराशिर्महोत्सवः महाक्रोधो महाज्वालो महाशान्तो महागुणः सत्यव्रता सत्यपरा सत्यसन्धा सतागतिः सत्येषा सत्यसङ्कल्पा सत्यचारित्रलक्षणः अन्तश्चरो ह्यन्तरात्मा परमात्मा चिदात्मकः रोचनो रोचमानश्च साक्षी रौर्जननार्दनः मुकुन्दो नन्दनिष्प्रन्द स्वर्णबिन्दुपुरन्दरः अरिन्दम सुमन्दश्च कुन्दमन्दारः सवान् स्कन्दनारूढचण्डागो ह्यनन्दीनन्दनन्दनः अनसूयानन्दनो त्रिनेत्रानन्दसुनन्दवान् शङ्खवान् रुकञ्जकर कुङ्कुमाङ्को जयाङ्कुशः अम्भोजामकरन्दाढ्यो निष्कृङ्को गरुपङ्किलः इन्द्रश्चन्द्ररथश्चन्द्रोतिचन्द्रश्चन्द्रभासकः उपेन्द्र इन्द्रराजश्च वागीन्द्रश्चन्द्रलोचनः प्रत्युक्पराक्परन्धाम परमार्था परातृतः अपारवाक्परागामी पारवारपरावरः सहस्वानर्थदाता च सहनासाहसी जयी तेजस्वी वायुविशखी तपस्वी तापसोत्तमः ऐश्वर्योद्भूतिकृद्भूतिरैश्वर्याङ्गकलापवान् अम्बोधिशायि भगवान् सर्वज्ञ सामपारगः महायोगी महाधीरो महाभोगी महाप्रभुः महावीरो महातुष्टिर्महापुष्टिर्महागुणः महादेवो महाबाहुर्महाधर्मो महेश्वरः समीपगो दुरागामी स्वर्गमार्गानिरर्गलः नगो नगधरो नागो नागेशो नागपालकः हिरण्मया स्वर्णरेता हिरण्याचिर्हिरण्यदः गुणगण्य शरण्यश्च पुण्यकीर्तिपुरागणः जन्यभृजन्यसन्नद्धो दिव्यपञ्चायुधो वशी दौर्जन्यभङ्गपर्जन्य सौजन्यनिलयो लयः जलन्धरान्तको भस्म दैत्यनाशी महामनः श्रेष्ठश्रविष्ठो धागिष्ठो गरिष्ठो गरुडध्वजः ज्येष्ठो द्रढिष्ठो वरिष्ठो द्रागियान् प्रणवफणिः सम्प्रदायकरस्वामी सुरेशो माधवो मधुः निर्निमेषो विधिर्वेद बलवान् जीवनं बली स्मर्ता श्रोता विकर्ता च ध्याता नीता सम्मे समः होता पोता महावक्ता रन्ता मन्ता खलान्तकः दाता ग्रहायिता माता नियन्तानन्तवैभवः
गोप्ता गोपयिता हन्ता धर्मजागरितादवः कर्ता क्षेत्रकरक्षेत्रप्रदक्षेत्रज्ञ आत्मवित् क्षेत्री क्षेत्रहर क्षेत्रप्रियक्षेमकरो मरुत् भक्तिप्रदो मुक्तिदायी शक्तिदो मुक्तिदायकः शक्तियुज्मुक्तिकस्रग्री सुक्तिराम्नाय सुक्तिगः धनञ्जयो धनाध्यक्षो धनिको धनधाधिपः महाधनो महामानी दुर्योधनविमानितः रत्नाकरो रत्नरोचि रत्नगर्भाशयशुचिः रत्नसानो निधिर्मौली रत्नभरत्नकङ्कणः अन्तर्लक्ष्योऽन्तरभ्यासी चान्तर्येदोजितासनः अन्तरङ्गो दयावांशाहन्त्यर्मायो महार्णवः सरससिद्धरसिका सिद्धिसाध्या सदा गतिः आयुप्रदो महायुष्मानर्चिष्मानौषधीपतिः अष्टशिरष्टभागोष्टककुव्याप्ता यशोवती अष्टपदा सुवर्णाभो हष्टमूर्ति श्रीमूर्तिमान् अस्वप्ना स्वप्नगा स्वप्ना सुस्वप्ना फलदायकः दुःस्वप्ना ध्वंसको ध्वस्त्या दुर्निमित्ता शिवङ्करः सुवर्णवर्णसम्भाव्यो वर्णितो वर्णसम्मुखः सुवर्णमुखरीतिरा शिवध्याता पदाम्बुजः दाक्षायणी वचस्तुष्ट्या धूर्वासो दृष्टिगोचरः अम्बरीषव्रतप्रीतो महाकृत्तिविभञ्जनः महाविचारकध्वंसी कालसर्पाभयातकः सुदर्शनकालमेघश्यामश्रीमन्त्रभावितः हेमाम्बुजसरस्नायी श्रीमनोभाविताकृतिः श्रीप्रदत्ताम्बुजस्वग्री श्रीकेली श्रीनिधिर्भवः श्रीप्रदो वामनो लक्ष्मीनायकश्च चतुर्भुजः सन्तृप्तस्तन्प्रीतोस्थिरस्नाता सौख्यप्रदर्शकः अगस्त्यस्तुतिसंहृष्टो दर्शिता व्यक्तभावनः कपिलाची कपिलवान् सुस्नाताघाविपाटनः वृषा कपिस्वामी मनोन्तस्थितविग्रहः वह्निप्रियोर्धसम्भाव्यो जनलोकाविदायकः वह्निप्रभो वह्नितेजा शुभाभीष्टप्रदो यमी वारुणक्षेत्रनिलयो वरुणो वारणाचितः वायुस्थानकृतावासो वायुगो वायुसंवृतः यमान्तको बीजननो यमलोकानिवारणः यमिनामाग्रगण्यश्च संयमी यमभावितः इन्द्रोद्यानसमीपस्था इन्द्रदृग्विषयप्रभुः यक्षराट्सरसीवासो ह्यक्षयन्निधिकोशकृत् स्वामितीर्थकृतावासा स्वामिध्येयो ह्यदक्षजः वराहादृष्टतीर्थाभिसेविताङ्घ्रिसरोरुह पाण्डुतीर्थाभिषिक्ताङ्गो युधिष्ठिरवरप्रदः भीमान्तकरणारूढा श्वेतवाहनसख्यवान् नकुलाभयदो माद्री सहदेवाभिवन्दितः कृष्णाशपथसन्धाता कुन्तीस्तुतिरतोदमी नारदादिमुनिस्तुत्यो नित्यकर्मापरायणः दर्शिता व्यक्तरूपश्च वीणानादप्रमोदितः षट्कोटितीर्थचर्यवान् देवतीर्थकृताश्रमः बिल्वामलज्जलस्नाहि सरस्वत्यम्बुसेवितः तुम्बुरूदकसंसृष्टा जनचित्ततमोपः मत्स्यवामनकूर्मादितीर्थराजा पुराणभृत् चक्रध्येयपदाम्भोज शङ्खपूजितपादुकः रामतीर्थविहारी च बलभद्रप्रतिष्ठितः जामदग्न्यसरस्तीर्थजलसेचनतर्पितः पापापहारिकीलाला सुस्नाता विघ्नाशनः नभो गङ्गाभिषिक्तश्च नागतीर्थाभिषेकवान् कुमाराधारतीर्थस्थो वटुवेषासुमेखलः वृद्धस्य सुकुमारत्वप्रदः सौन्दर्यवान् सुखी प्रियं वदो महाकुक्षिरिक्ष्वाकुकुलनन्दनः नीलगोक्षीरधाराभूर्वराहालचलनायकः
भरद्वाज प्रतिष्ठावान् बृहस्पतिविभावितः अञ्जनाकृतपूजवान् आञ्जनेयकराचितः अञ्जनाद्रिनिवासश्च मुञ्जकेशः पुरन्दरः किन्नरद्वयसम्बन्धी बन्धमोक्षप्रदायकः वैखानसमखारम्भो वृषज्ञेयो वृषाचलः वृषकाय प्रवेत्ता च क्रीडनाचारसम्भ्रमः सौवर्चालेयविन्यस्तराज्यो नारायणप्रियः दुर्मेधो भञ्जकप्राज्ञो ब्रह्मोत्सवमहोत्सुकः भद्रासुरशिरश्चैत्र भद्रक्षेत्री सुभद्रवान् मृगयाक्षी न सन्नाः शङ्कराचार्यतुष्टितः स्थाणुस्थो वैनतेयाङ्गा भावितो शशरीरवान् भोगीन्द्रभोगसंस्थानो ब्रह्मादिगणसेवितः सहस्रार्कचटाभास्वाद्विमानान्तास्थितो गुणी विश्वक्सेनकृतस्तोत्र सनन्दनवरीकृतः जाह्नव्याधिनदीसेव्या सुरेशाद्याभिवन्दितः सुराङ्गनानृत्यपरो गन्धर्वोद्गायनप्रियः राकेन्दुसकाशनख कोमलाङ्घ्रिसरोरुहा कच्छपप्रपदकुन्द गुल्हुका स्वच्छकूर्मरः मेदुरस्वर्णवस्त्राढ्य कटिदेशस्तमेकलः प्रोल्लसच्चूरिकाभास्वात् कटिदेशाशुभङ्करः अनन्तपद्मजस्ताननाभिर्मौक्तिककामलिकः मन्दाराचाम्पेयमाली रत्नाभरणसंवृतः लम्बयज्ञोपवीति च चन्द्रश्रीखण्डलेपवान् वरदोभयदक्षक्रीशम्बिकौस्तुभदीप्तिमान् श्रीवत्साङ्कितवक्षाक्षो लक्ष्मीसंश्रितधूर्ततः नीलोत्रुलनिभाकारः शोणम्भोजसमाननः कोटिमन्मथलावण्यश्चन्द्रिकास्मितपूरितः सुधाश्वचोर्वपुण्ड्रश्च कस्तूरीतिलकाञ्चितः पुण्डरीकेक्षणस्वच्छो मौलिशोभाविराजितः पद्मस्तपद्मनाभश्च सोममण्डलगोबुधः वह्निमण्डलगसूर्य सूर्यमण्डलसंस्थितः श्रीपतिर्भूमिजानिश्च विमलाद्याभिसंवृतः जगत्कुटुम्बजनितरक्षककामितप्रदः अवस्थात्रययन्ता च विश्वतेजस्वरूपवान् ज्ञप्तिर्जेयो ज्ञानगम्यो ज्ञानातीतासुरातिगः ब्रह्माण्डतर्बहिर्व्याप्तो वेङ्कटाद्रिगदाधरः वेङ्कटाद्रिगदाधर ॐ नमाहिति एवं श्रीवेङ्कटेशस्य कीर्तितं परमाद्भुतम्।